ఓం నమో భగవతే వాసుదేవాయ. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్య ధృతవక్త్రాద్యా పారిషద్యా పరశదం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. వ్యాసం వసిష్ఠనప్తారం శక్తే పౌత్రమకల్మషం పరాశరాత్మజం వందే సుగతాదం తపోనిధిం. వ్యాసాయ విష్ణురూపాయ వ్యాసరూపాయ విష్ణవే నమో వై బ్రహ్మనిధయే వాసిష్ఠాయ నమో నమః. అవికారాయ శుద్ధాయ నిత్యాయ పరమాత్మనే సదైకరూపరూపాయ విష్ణవే సర్వజిష్ణవే. యస్య స్మరణమాత్రేణ జన్మ సంసారబంధనాద్ విముచ్యతే. నమస్తస్మై విష్ణవే ప్రభవిష్ణవే. ఓం నమో విష్ణవే ప్రభవిష్ణవే. శ్రీవైశంపాయనోవాచ శ్రుత్వా ధర్మానశేషేణ పావనాని చ సర్వశః యుధిష్ఠిరశ్చాन्दనవం పునరేవాభ్యభాషద. శ్రీయుధిష్ఠిరోవాచ కిమేకం దైవతం లోకే కిం వాప్యేకం పరాయణం స్తువందకం కమర్చంద ప్రాప్నయుర్మానవా శుభం को धर्म सर्वधर्माणां भवतः परमो मदः किं जन्मुच्यते जन्तुर्जन्म संसारबन्धनात्. श्रीभीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यञ्च यजमानस्तमेव च. अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिको भवेत्. ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मदः. यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यपिता. यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेवैवक्षये. तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुनाम सहस्रं मे शृणु पापभयापहम्. यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये. ऋषिर्नाम्ना सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तदा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्तिर्ते विनियुज्यते. विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्. अस्य श्रीविष्णुदिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकी नन्दनस्रष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः शङ्खभृन्नदगी चक्रीति कीलकम् शाङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामसामकसामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः ध्यानम्. क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां माला क्लुप्तास्तनतस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरजितैर्मुक्तपीयूषवर्षैः आनन्दीन पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वेदसुलनीलचन्द्रसूर्यो च नेत्रे कर्णावाशाशिरो दौर्मुखमभिदग्नौ यस्य वास्तेमब्धिः अन्धस्थं यस्य विश्वं सुरनरगरगोभोगिगन्धर्वदैत्यैः चित्रं डं रम्यते त्रिभुवनभूषं विष्णुमीशं नमामि. ओ नमो भगवते वासुदेवाय. शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वागारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयं सर्वलोकैकनाथम्. मेघश्यामं पीतकौशेवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं. सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीर्वेक्षणं सकारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं. छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमद्भुतश्याममायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यमाभाव्यं सहितं कृष्णमाश्रये. नमो भगवते वासुदेवाय. ओम विश्वस्मै नमः.
ओम विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतानिन्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयं भूषं महास्वनः अनादिनिधनौ धाता विधाधातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्पष्टस्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोकिताक्षप्रदर्दनः प्रभुदस्त्रिगुप्ताम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतरात्मवान् सुरेश शरणं शर्मा विश्वरेदा प्रजाभवः अहः संवत्सरो व्याळ प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषागपिरमेयात्मा सर्वयोगविनस्वतः वसुर्वसुमना सत्य समात्मा संविदः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुजिश्रवाः अमृतशाश्वतस्ताणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः धर्माध्यक्षकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंशश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनगो विजयो जेदा विश्वयोनिः पुनर्वसुगो उपेन्द्रो वामनः प्रांशुरमोघशुचिरुजितः अदीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादुदिः अनिर्देशो वपु श्रीमान् अमे आत्मा महाधृदित् महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्बतिः मरीचिर्दमनो हंस सुवर्णो भुजगोत्तमः हिरण्यनाभ सुदभा पद्मनाभ प्रजापतिः अमृत्यो सर्वदृसिंह सन्दादा सन्धिमान् स्थिरः अजो दुर्मर्शन शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरु तमो धाम सत्य सत्यपराक्रमः निमिषो निमिषस्रग्वे वाजस्परिदुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः अगः संवर्तगो वह्निरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधु जघ्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्युजिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुगो नैकरूपो बृहद्रूप शिबिविष्टप्रकाशनः ओजस्तेजो दुदिधर प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रचन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगदस्सेदु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवन पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगाधिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतिदप्राणप्राणदो वासवानुजः अभानिन्द्रदिष्टानमप्रमित्तप्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणुस्तार शूरशौर्यजनेश्वरः अनुकूल सदावर्त पत्नी पद्मनिपेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भ शरीरभृत् महर्दरुद्धो वृद्धात्मा महाशोगरुडध्वजः अदुलशर्वो भीम समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समतिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिदाशनः उद्भवक्षोभनो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गगनो गुहः व्यवसायो व्यवस्थान संस्थानस्थानतो ध्रुवः परति परमस्पष्ट तुष्ट पुष्ट सुभेक्षणः रामो विरामो विरदो मार्गो नेयो नेयो नेयः वीरशक्तिवदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राण प्राणद प्रणव प्रदुः हिरण्यगर्भ शत्रुघ्न व्यातो वायुरदोक्षजः मृदु सुदर्शन काल परमिष्टि परिग्रहः उग्र संवत्सरो देशो विश्रामो विश्वदक्षिणः विस्तारस्तावनस्तानो प्रमाणं बीजमव्ययम् अर्थो महाघोषो महाभोगो महाधनः अनिर्विण्णस्तविष्टोभुर्धर्मयूपो महामगः
नक्षत्र नेमिर्नक्षत्रे क्षम क्षाम समीहनगा यज्ञ इज्जो महेजज्ज क्रतु सत्रम सदांगतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञानमुत्तमम् सुहृद सुमुग सूक्ष्म सुगोग सुगद सुहृद मनोहरो जिदक्रोधो वीरबाहुर्विदार्णका स्वापन स्वविशोव्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्सी रत्नगर्भोदनीश्वरः धर्मगुद्धर्मगुद्धर्मी सदसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विदादा कृतलक्षणः गभस्तिनिमि सत्त्वस्ता सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपदुर्गोप्त ज्ञानगम्य पुरातनः शरीरभूत भृद्भोक्ता कबीन्द्रो भूरि दक्षिणः सोम भूमृत सोम पुरुजित् पुरुषत्तमः विनयोजय सत्यसन्तो दाशाख सत्वदाम्पतिः जीवो विनयिदा साक्षी मुकुन्दो मितविक्रमः अम्बो निन्द्र नन्दात्मा महोन्दिशयोन्दकः अजो महार्घ स्वभाव्या जिदो मित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मात्रविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिवतृतशान्त्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुषेण कनकागति गुह्यो गभीरो गहलो गुप्त चक्र गदाधरः वेदास्वांगो जिदकृष्णो संकर्षणच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्य सहिष्णुगतिसक्तमः सुधन्वा गण्डवरशो दारुणो द्रविणपदः दिव्यसर्वदृग्व्यासो वाजस्परिदयो निजः त्रसाम सामदस्साम निर्वाणं पेशकं पिशक सन्न्यासकृत्यमशान्तो निष्ठा शान्तिपरायणं शुभांग शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृतात्मा संशयिता क्षमकृच्छिपः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमदामरः श्रीध श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीगर श्रेय श्रीमालोकत्रयाश्रयः स्वच्छस्वङ्ग सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कृतिच्छिन्न संशयः उदीर्न सर्वदक्षक्षूरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोगशोगनाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्युक्योमितविक्रमः कालनेमिनिः वीर शौरी शूरजनीश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिका हरिः कामदेव कामपालः कामी कान्तकृतागमः अनिर्देश वपु विष्णु वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्म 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 ब्रह्मवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोदाहरणप्रियः पूर्णपूरयिदा पुण्यपुण्यकीर्तिनिरामयः अनुजवस्तीर्थकरो वसुरेदा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सकृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठा सन्निवासस्याबुलः भूदा वासो वासुदेव सर्वासो निलयो नलः दर्पः दर्पदो धृतो दुर्धरो दपराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः एगो नैग सवका किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमङ्गो वराङ्गचङ्गजाङ्गदी वीरका विषमशून्यो कृदाचीरचलञ्जलः अमानीमानदो मान्यो लोकस्वामीतलोकधृत् सुमेधा मेधजोधन्यः सत्यमेधाधराधरः तेजो वृषो दुदिधरः सर्वशस्त्रं प्रदाम्बरः प्रग्रहो निग्रहो व्यङ्गो नैगो शृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहो चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेदपाद समावर्तो निवृतात्मा दुर्जयो दुर्दिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग सुदन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्म कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रत्ननाभ सुलोचनः अर्को वाज सनशृङ्गी जयन्त सर्वविजयी सुवर्णबिन्दुरक्षोभ सर्वभगीश्वरेश्वरः महाक्रतो महागर्तो महाभूतो महानिधिः कुमुद कुन्दर कुन्द पर्जन्य पावनो निलः अमृताशु मृदवपु सर्वज्ञ सर्वतोमुखः सुलभ सुवृद सिद्ध शत्रुजिच्चतुर्तापनः नैग्रो दोदुम्बरश्वत्त चाणो नादनिशोधनः सहस्राक्षी सप्तजिह्वा सप्तैदा सप्तवाहनः अमूर्तिरन गोजन्त्यो भयकृद्भयनाशनः अनुर्बृहकृशस्थूलो गुणविर्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वं शोभंशवर्धनः भारकृद्वदिदो योगी योगीश सर्वकामदः आश्रमश्रवणक्षाम सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदयमिदादमः अपराजितः सर्वसगो नियन्दा नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियार्घोर्घ प्रियकृत्प्रीतिवर्धनः विकाय सद्गतिर्ज्योति सुरुजित्विदविद्बुभुः रविर्विरोचनः सूर्य सविता रविरोचनः आनन्दो कुतबुद्भोक्ता सुगतो नैगजोग्रजः अनिर्भिन्नस्तदा मर्षि लोकाधिष्ठानमद्भुतः सनात् सनातनदमः कपिलः कविरप्ययः स्वस्ति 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 दक्षिणः अरौद्र कुण्डली चक्रे विक्रमोर्जितशासनः
शब्दादिगा शब्दसगा शिशिर शर्वरीकरगा अक्रूरपेशलो दक्षो दक्षिणक्षमणामरगा विद्वतम वीदभय पुण्यश्रवणकीर्तनगा उत्तारणो दुष्कृतिका पुण्यो दुसप्ननाशनगा वीरकारक्षण संदो जीवन पर्यवस्थितगा अनन्तरूपो नन्दश्रीजितपन्युर्भयपगा चतुरश्लोक वीरात्मा विदिशो व्यादिशो दिशगा अनादिर्भुर्भुवो लक्ष्मी सुवीरा रुचिराङ्गतगा जननो जन जन्मादिर्भीमो भीमपराक्रमगा आधारनिलयो दादा पुष्पहास प्रजाग्रगा ऊर्ध्वगः सप्तदाचार प्राणद प्रणवप्रणगा प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनगा तत्त्वं तत्त्वविदेगात्मा जन्म मृत्युजरादिगः भूर्भुवस्वरस्तार सविदा प्रविदामगः यज्ञज्ञ परित्यक्नो यज्ञाङ्गो यज्ञवाहनगा यज्ञभृत्यग्नकृतग्नि यज्ञभुक्यज्ञसाधनगा यज्ञान्तकृत्यह्यगुह्य अन्नाद एव च आत्मयोनि स्वयं जातो वैखानः समगायनगा देवगी नन्दन सृष्ट क्षितीश पावनाशनगा शङ्खवृणदगी चक्री शाङ्गधन्वा गदाधरगा रथाङ्गपाणि रक्षोभ्य सर्वप्रकरणायुधगा सर्वप्रकरणायुधो नमः वनमाली गदी शंकी शंकी चक्री चनंदगी श्रीमन्नारायणो विष्णु वासुदेव परीक्षितु वनमाली गदी शंगी शंकी चक्री चनंदगी श्रीमन्नारायणो विष्णु वासुदेव परीक्षितु वनमाली गदी शंकी शंकी चक्री चनंदगी श्रीमन्नारायणो विष्णु वासुदेव परीक्षितु श्री वासुदेव परीक्षितो नमः इदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्या नाम शेषेण प्रकीर्तितं य इदं शृणुया नित्यं यच्चापि परिकीर्तयेत् नाशुभं प्राप्नुया किञ्चित् सौमुत्रे गजमानभः वेदान्तको ब्राह्मणः साक्षत्रियो विजयी भवेत् वैशोधन समृद्धस्य क्षुत्रसुगममाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामनवाप्नुयात् कभि प्रजाति चाप्नुयात् प्रजाः भक्तिमान्य सदोदाय शुद्धिगतकथमानसः सहस्रं वासुदेवस्य नाम्ना मेदत् प्रकीर्तयेत् यश प्राप्नोति विबलं यादि प्राधान्यमेव च अजलां श्रेय प्राप्नोति श्रेय प्राप्नोतनुत्तमं न भयं क्वचिदाप्नोर्य वीर्यं तेजश्च विन्दति भवद्यरोगो दुधिमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगात् बन्धो मुच्यते बन्धनात् भयान् मुच्चेद भेदस्तु मुच्चेदामना आवदगा दुर्गा नत्यदरत्याशु पुरुषोत्तमं सुवन्नाम सहस्रेण नित्यं भक्ति समन्वितगा वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वभाव विशुद्धात्मा यादि ब्रह्म सनातनं न वासुदेव भक्ता नाम शुभं विद्यते क्वचित् जन्म मृत्युञ्जरा व्याधि भयं नैवोपजायते इमं स्तव मदीयाना श्रद्धा भक्ति समन्वितगा युज्येतात्मसुखशान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे दिवसचन्द्रार्क नक्षत्रं कं दिशो दुर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुर गन्धर्वं साक्षोरगराक्षसं जगद्वशे वर्तते तं कृष्णस्य चराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो ब्रह्मधृतिः वासुदेवात्मनज्ञः क्षेत्रं क्षेत्रज्ञः च सर्वागमनामाचार प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रपुरच्युतः ऋषयपीतरौ देवा महाभूतानि दातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवं योगोज्ञानं तदा सांख्यं विद्या शिल्पादिकर्मज वेदाशास्त्राणि विज्ञानमेधस्तर्वं जनार्दनात् एको विष्णु महद्भूतं पृथद्भूतान्यनेकशः त्रिलोकान् व्यापभूतात्मा भुक्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठते चत्पुरुष श्रेय प्राप्त सुखानि च विश्वेश्वरमजं देवं जगदप्रभुमव्ययं भजन्ति ये पुष्कराक्ष नदे अधिपराभवं नदे अधिपराभवं नमेति श्री अर्जुनोवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तमा भक्तानां नरुत्तानां त्राता भवजनार्दना श्री भगवानुवाच यो मा नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुतेव न संशयः सुदेव न संशयो नमेति श्रीव्यासोवाच वासनाथासुदेवस्य वासदम्भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुतो नमेति श्रीपार्वतीवाच केनोपायेन लघुना विष्णु नाम सहस्रकं पठितेर्पण्डित नित्यं स्तोतुमिच्छाम्यहं प्रभो श्री ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरान्ने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्य राम नाम वरान्ने श्रीराम नाम वराननो नमेति श्री ब्रह्मोवाच नमो सनन्दाय सहस्रमूर्ते सहस्रपादाय शिरोर्भागवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिगदार्णे नमः सहस्रकोटिगदार्णे नमो नमेति श्री सञ्जयवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्री विजयभूतिर्ध्रुवा निधिर्मधिर्मम श्री भगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे अर्थाविशनाशिद्रातभीता घोरेषु च व्याधिशो वर्तमानाः सत्कीर्तनारायण शब्दमात्रं मिं तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय यदि समर्पयामि ओं नमो भगवते वासुदेवाय।